सर्वेभ्यो नमस्कारः। श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। देवतासु प्रथमस्थानीयः गणपतिः पार्वतीनन्दनः गजवक्त्रः एकदन्तः लम्बोदरः सर्वाभीष्टप्रदः सर्वसिद्धिप्रदाता इत्यादिभिः नामभिः स्तूयते। अयं विघ्ननाशकोऽपि अस्ति। अतः सर्वेषां कार्याणां प्रारम्भेव निर्विघ्नपरिसमाप्त्यर्थं विघ्नेशपूजनं क्रियते। अद्य वयं गणेशपञ्चरत्नस्तोत्रं पठामः। इदं स्तोत्रं श्रीमच्छङ्करभगवत्पादविरचितमस्ति। नाम्ना एव ज्ञायते अस्मिन् स्तोत्रे 5 श्लोकाः सन्ति। अध्ययनार्थम् आलापनार्थं च सरलं स्तोत्रमस्ति। अतः बालकानां कृतेपि पठनाय सुयोग्यमस्ति। श्लोके वर्तमानानां पदानाम् अर्थं ज्ञात्वा स्तूयते चेत् मनसि तदनुसृतभावः स्फुरति। संस्कृतछात्राः वयं संस्कृतेन पदानाम् अर्थम् अधीमहे। तदर्थं सरलसंस्कृतभाषया अयं लघु प्रयासः। दोषाः क्षन्तव्याः। श्रीगुरुभ्यो नमः। श्रीगणपतये नमः। प्रथमः श्लोकः। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेभदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेभदैत्यकं नताशुभाशुनाशकं तं विनायकं नमामि इति अन्वयः। तं विनायकं नमामि। नमामि इति क्रियापदम्। कर्ता कः स्यात्? अहम्। अहं नमामि। अहं कं नमामि? अहं विनायकं नमामि। अहं तं विनायकं नमामि। कीदृशं विनायकं नमामि? विशेषणानि पठामः। मुदाकरात्तमोदकं नमामि। करेण मुदया आत्तानि मोदकानि येन सह तं। सर्वाणि विशेषणानि पुल्लिङ्गे द्वितीया विभक्तौ एकवचनरूपाणि। करः हस्तः। मुदा आनन्दः। आप्तं गृहीतम्। आङ् उपसर्गपूर्वक दा धातोः क्त प्रत्ययान्तरूपम्। मोदकं खाद्यविशेषः। गणेशः मोदकप्रियः इति वयं जानीमः। विनायकेन सामोदं पाणिना मोदकानि गृहीतानि सन्ति। तं विनायकं नमामि। श्लोकारम्भे मोदशब्दः मङ्गलं सूच्यते। सदा सर्वदा विमुक्तिसाधकं। विमुक्तिः मोक्षः। साधकः निष्पादकः। विमुक्तेः साधकः तं। विनायकः मुक्तिदः अस्ति। सदा भक्तान् मोक्षमार्गं प्रति नयति। अग्रे कलाधरावतंसकं। कलाः धरतीति कलाधरः कः? चन्द्रः। अवतंसकं शिरोभूषणं। चन्द्रः शिरोभूषणं यस्य सः तं। विनायकस्य शिरसि चन्द्रकला विलसति।
विलासी लोकरक्षकम्। लोकः विलासी अस्ति। भोगलीलासु व्यापृतस्य लोकस्य रक्षकः तम्। विलासिनः लोकस्य रक्षकः तम्। अनायकैकनायकम्। अविद्यमानः नायकः येषां ते अनायकाः, अनाथाः। अनायकानाम् एकनायकः तम्। अनाथानाम् एकनाथं नमामि। विनाशितेभदैत्यकम्। विनाशितः इभदैत्यः येन सह तम्। इभ गजः, दैत्यः असुरः। इभदैत्यः गजासुरः इति असुरभेदः। गजासुरहन्तारम्। नताशुभाशुनाशकम्। नतानाम् अशुभानाम् आशुनाशकः तम्। नम्राणां भक्तानाम् अशुभानि दुःखानि शीघ्रं नाशयति विनायकः तं नमामि। तं विनायकं नमामि। एतादृशं श्रेष्ठं विनायकम् अहं नमामि। विनायको विघ्नराज द्वैमातुरगणाधिपाः अप्येकदन्त हेरम्ब लम्बोदर गजाननाः इति। गणपतेः एतानि नामानि अमरकोशे सन्ति। विनायकः इति प्रथमं नाम। विशिष्टः नायकः, विशेषेण नयति अस्मान्। यथा उत्तमः नायकः सर्वदा अग्रेसरः सन् सर्वान् विघ्नान् वारयति, सर्वान् अग्रे च नयति, तथा भक्तान् नयति विनायकः। नमामि। नमु धातोः परस्मैपदे लटि उत्तमपुरुष एकवचनं रूपम्। मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशितेभदैत्यकं नताशुभाशुनाशकं तं विनायकम् अहं नमामि। द्वितीयः श्लोकः। न ते तरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। न ते तरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं परात्परं निरन्तरं तम् आश्रये। आश्रये इति क्रियापदम्। अहम् आश्रये, अहं तम् आश्रये। कीदृशं तम् आश्रये? न ते तरातिभीकरम्। गणेशः अतिभीकरः अस्ति। केषाम् अतिभीकरः? अस्माकं न ते तराणां कृते अतिभीकरः। ये नतेभ्यः इतराः सन्ति, अर्थात् ये नमनादिकं न कुर्वन्ति तेषां कृते अतिभीकरः भवति। भीकरः भयङ्करः, भयं करोति। तेषां नतेतराणां जन्म मृत्युजरा व्याधि भयं भवति। नवोदितार्कभास्वरं। नवोदितः अर्कः इव भास्वरः तम्। अर्कः सूर्यः, नवोदितः अर्कः बालार्कः उदयसूर्यः। तद्वत् भास्वरः शोभमानः तम्। प्रकाशस्वरूपं कोटिसूर्यसमप्रभ इति वयं श्रुतवन्तः खलु। भासते इति भास्वरः वरच् प्रत्ययान्तशब्दः। तम् आश्रये। नमत्सुरारिनिर्जरं। नमन्तः सुरारयः निर्जराः च यम्। सुरारिः सुराणामरिः असुरः, निर्जराः देवाः, निर्गता जरा यस्मात् एभ्यः वा ते। अमरा निर्जरा देवास्त्रिदशा विबुधाः सुराः इति
अमरकोशे देवानां नामानि सन्ति। नामानि इतोपि सन्ति। सुरासुरैः पूजितम् न ताधिकापदुद्धरम्। नतानाम् अधिका या आपत्, महती आपत्, तस्याः उद्धरः तम्। आपत् बान्धवः तम्। आपत् नाम विपत्, विपत्तिः। सुरेश्वरं, सुराणाम् ईश्वरं, देवश्रेष्ठं। निधीश्वरं, निधीनाम् ईश्वरः तम्। धनाधिपं, कुबेरस्य कोशे नवनिधयः सन्ति, तेषाम् ईश्वरः तम्। गजेश्वरं, गजानाम् ईश्वरः तम्। गजतुल्यशक्तीनाम् अधिनायकः तम्। गणेश्वरं, गणानाम् ईश्वरः, महादेवस्य भूतगणः प्रमथगणः तस्य ईश्वरः गणपतिः। भूतगणः प्रमथगणः इत्यर्थे एव नास्ति, पञ्चभूतानि तथा तेभ्यः उत्पन्नः समस्त चराचरगणः सर्वस्यापि गणस्य ईश्वरः गणपतिः इति आचार्याः वदन्ति। महेश्वरं, महान् च असौ ईश्वरश्च, सर्वश्रेष्ठः तम्। परात् परं, परात् श्रेष्ठादपि परः, श्रेष्ठः परमात्मानं परब्रह्म तं, तं गणेश्वरं निरन्तरं सन्ततम् आश्रये, सदा तम् आश्रये, शरणं प्रपद्ये। आङ् उपसर्गपूर्वात् श्रृञ् सेवायां धातोः लट्लकारे उत्तमपुरुषे एकवचनं रूपम्। तो नतेतराति भीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं, निधीश्वरं, गणेश्वरं, गजेश्वरं, महेश्वरं, परात् परं निरन्तरं तम् अहम् आश्रये। तृतीयः श्लोकः। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रम् अक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां भास्वरं नमस्करोमि। नमस्करोमि इति क्रियापदम्। अहं नमस्करोमि। अहं कं नमस्करोमि? समस्तलोकशङ्करं, समस्तलोकानां शङ्करः तं नमस्करोमि। शङ्करोतीति शङ्करः मङ्गलदायकः, सर्वेभ्यः सुखं ददाति। निरस्तदैत्यकुञ्जरं, निरस्तः दैत्यकुञ्जरः येन सह तं निराकृतः प्रतिहतः इति निरस्तशब्दस्य अर्थः। निर उपसर्गः असुधातुः क्त प्रत्ययान्त रूपम्। दैत्यः असुरः, कुञ्जरः हस्ती, प्रशस्तः कुञ्जः अर्थात् हनुः, दन्तः वा अस्ति अस्य इति। दैत्यकुञ्जरः गजासुरः इत्यर्थे, अथवा दैत्याः कुञ्जराः इव मदान्विताः भवन्ति। तो निरस्ताः प्रतिहताः मदान्विताः दैत्याः येन सह तम्। दरेतरोदरं, दरशब्दः ईषदर्थे अल्पं, दर इतर नाम अनल्पं। स्थूलोदरः, तुन्दिलः, लम्बोदरः तं, तं नमस्करोमि। समस्तप्रपञ्चः तस्मिन् कुक्षौ निक्षिप्तः अस्ति, अतः उदरस्य वैपुल्यं। वरं श्रेष्ठं, वरेभवक्त्रं,
परेभस्य उत्तमगजस्य वक्त्रम् आननम् एव वक्त्रं यस्य सः परगजाननम् अक्षरं न क्षरतीति अक्षरः नाशरहितः अव्ययः नित्यः तं नमस्करोमि। कृपाकरं कृपायाः आकरः खनिः कृपालुः दयालुः कृपासागरः तं नमस्करोमि। क्षमाकरं क्षमायाः आकरः क्षमानिधिं क्षमामूर्तिं क्षमा नाम क्षान्तिः तितिक्षा इति। नमस्कृतां नमस्कृत क्युबन्तं शब्दः तस्य षष्ठी बहुवचनं रूपं नमस्कृतां नमनं कुर्वतां मुदाकरं तेषाम् आनन्ददायकः अस्ति। तं यशस्करं श्रेयस्करं यशः करोति कीर्तिं करोति। मनस्करं तेभ्यः मनोधैर्यं ददाति तेषां मनः शोभनं करोति। सद्बुद्धिप्रदः अस्ति तं नमस्करोमि। भास्वरं प्रकाशस्वरूपिणं दीप्तिमन्तं तप्तकाञ्चनसन्निभम् इति वयं श्रुतवन्तः ननु तादृशं नमस्करोमि अहं नमामि। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरं कृपाकरं क्षमाकरं नमस्कृतां मुदाकरं यशस्करं मनस्करं भास्वरम् अहं नमस्करोमि। चतुर्थः श्लोकः। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं पुराणवारणम् अहं भजे भजे अहं भजे। कं भजे? अकिञ्चनार्तिमार्जनं भजे। मार्ज्यते इति मार्जनः अपाकरोति आर्तीनां मार्जनं करोति केषाम्? अकिञ्चनानाम्। अकिञ्चनः कः? नास्ति किञ्चन यस्य दरिद्रः। आर्तिः दुःखं दरिद्राणां दुःखानां सम्मार्जकः निवारकः गणपतिः। दारिद्र दुःखं शमयति गणेशः। चिरन्तनोक्तिभाजनं चिरं भव इति चिरन्तन चिरन्तनीया उक्तिः तस्याः भाजनं पुराणवचनानां भाजनं पात्रीभूतं वेदवाक्यविषयीभूतं वेदेषु पुराणेषु च संस्तुतम्। अग्रे पुरारिपूर्वनन्दनं पुराणाम् अरिः त्रिपुरान्तकः महादेवः महादेवस्य पूर्वनन्दनः प्रथमसन्तानः तं भजे। सुरारिगर्वचर्वणम् असुराणाम् अहङ्कारस्य चूर्णनं करोति दैत्य दर्पनाशकः अस्ति तं सुरारिगर्वचर्वणं भजे। प्रपञ्चनाशभीषणं भीषयते इति भीषणः दारुणः प्रपञ्चनाशः इव भीषणः अथवा प्रपञ्चनाशार्थं भीषणशक्तियुक्तः अत्युग्रशक्तियुक्तः कालरौद्रः इव भीषणः तं भजे। धनञ्जयादिभूषणं धनञ्जयः नागभेदः सर्पादिभूषकः भगवान् गणपतिः नागयज्ञोपवीतं धरति मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनम् इति अन्यस्मिन् स्तोत्रे अस्ति खलु। धनञ्जयादि
आदिशब्देन अन्ये नागविशेषाः अपि लक्ष्यन्ते। शेषः प्रथमतो जातः वासुकिस्तदनन्तरम् ऐरावतस्तक्षकश्च कार्कोटकधनञ्जयो इति नागभेदानां कश्चन श्लोकः। कपोलदानवारणम्। कपोलप्रदेशे मदजलं स्रवति उत्तमगजानां लक्षणम्। तं तादृशं वारणं गजं मतङ्गजो गजो नागः कुञ्जरो वारणः करी इति अमरकोशे गजस्य नामानि सन्ति। दानं नित्यस्य मदजलम् इत्यर्थोऽपि अस्ति। दानवारि अथवा मदजल सान्निध्यं गजस्य उत्कर्षं सूचयति। पुराणवारणं पुरातनं चिरन्तनं गणेशम् आदिगणपतिं भजे अहं नमामि। तो अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं पुराणवारणम् अहं भजे। पञ्चमः श्लोकः। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। नितान्तकान्तदन्तकान्तिम् अन्तकान्तकात्मजम् अचिन्त्यरूपम् अन्तहीनम् अन्तरायकृन्तनं योगिनां हृदन्तरे निरन्तरं वसन्तमेव तम् एकदन्तमेव सन्ततं तं विचिन्तयामि। तं विचिन्तयामि अहं तं विशेषेण चिन्तयामि। कम् इति पश्यामः। नितान्तकान्तदन्तकान्ति नितान्तमतिशयः नितान्तकान्त कान्त सुन्दर वश्य दन्तकान्तिः यस्य तम् अतिशयेन सुन्दर दन्तकान्तिः यस्य सः तम् अत्याकर्षक दन्तशोभा गणपतेः तं विचिन्तयामि। अन्तकान्तकात्मजम् अन्तकस्य अन्तकः कालकालः अन्तकान्तकः अन्तकान्तः तस्य आत्मजः पुत्रः अन्तकः कालः अन्तकः द्वितीयस्य पदस्य अर्थः नाशकः। मृत्युञ्जयः महादेवः शिवस्य पुत्रः तं विचिन्तयामि। अचिन्त्यरूपं न चिन्त्यम् अचिन्त्यम् अचिन्त्यं रूपं यस्य सः तं दुर्ज्ञेयरूपं दुर्ग्राह्यम् अस्य नियतं रूपं न केनचित् चिन्तयितुं शक्यते। मनसः साकल्येन अविषयमस्ति अविषयः अस्ति तु तं विचिन्तयामि। अन्तहीनम् अनन्तम् अन्तरहितं विचिन्तयामि। अन्तरायकृन्तनम् अन्तरायः नाम विघ्नः विघ्नो अन्तरायः प्रत्यूहः इति अमरकोशे। कृन्तनं छेदनं विघ्ननाशकं विचिन्तयामि। योगिनां योगयुक्तानां समाधिस्थानां हृदन्तरे मनसि हृदयपुण्डरीके निरन्तरं सदा वसन्तं वर्तमानं वसुधातोः शत्रन्तं रूपं पुल्लिङ्गे द्वितीया एकवचने वसन् वसन्तो वसन्तः वसन्तं वसन्तो वसतः निवासं कुर्वन्तं तम् एकदन्तमेव एकः दन्तः यस्य एकदन्तः तमेव अन्यत् किमपि न एकाग्र्य बुद्ध्या तम् एकदन्तमेव सन्ततं सदा विचिन्तयामि अहं ध्यायामि अहं स्मरामि। नितान्तकान्तदन्तकान्तिम् अन्तकान्तकात्मजम् अचिन्त्यरूपम् अन्तहीनम् अन्तरायकृन्तनं
योगिनां हृदन्तरे निरन्तरं वसन्तमेव तम् एकदन्तमेव तं सन्ततम् अहं विचिन्तयामि। अधुना फलश्रुतिं पठामः। महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति स्वचिरात्। अन्वयः महागणेशपञ्चरत्नं यः अन्वहम् आदरेण गणेश्वरं हृदि स्मरन् प्रभातके प्रजल्पति सः अचिरात् अरोगताम् अदोषतां सुसाहितीं सुपुत्रतां समाहितायुः अष्टभूतिं च अभ्युपैति। महागणेशपञ्चरत्नं गणेशस्य ध्यानार्थं पञ्चश्लोकाः अस्माभिः अधीताः। ते पञ्चरत्नानि सन्ति, अमूल्यानि सन्ति। महागणेशपञ्चरत्नमिति इदं स्तोत्रं यः अन्वहम् अह्नि अह्नि प्रतिदिनम् आदरेण सादरम् आदरपूर्वकं गणेश्वरं हृदि स्मरन् गणेशं मनसि चिन्तयन् ध्यायन् मनसि अन्यत् चिन्तनं न भवेत्। प्रभातके प्रजल्पति प्रभातकाले उषसि प्रकर्षेण जल्पति स्तौति सः उपासकः अचिरात् शीघ्रम् अरोगताम् आरोग्यम् अदोषताम् दोषराहित्यं सुसाहितीं शोभनं साहित्यं साहित्यपाटवं सुपुत्रतां सत्पुत्रत्वं सत्पुत्रलाभं समाहितायुः दीर्घायुः अष्टभूतिम् अष्ट ऐश्वर्यं च अणिमा महिमा लघिमा गरिमा ईशित्वं वशित्वं प्राप्तिः प्राकाम्यम् एतानि अष्ट ऐश्वर्याणि एतानि अभ्युपैति प्राप्नोति लभते। अभि उपसर्गद्वयम् इणुगतो धातोः लट्लकारे प्रथमपुरुष एकवचनं रूपम् अभ्युपैति। महागणेशपञ्चरत्नं यः अन्वहम् आदरेण गणेश्वरं हृदि स्मरन् प्रभातके प्रभातकाले स्तौति प्रजल्पति सः अरोगताम् अदोषतां सुसाहितीं सुपुत्रतां समाहितायुः अष्टभूतिं च अचिरात् अभ्युपैति इति फलश्रुतिः। इति श्रीमच्छङ्करभगवतः कृतौ श्रीगणेशपञ्चरत्नं सम्पूर्णम्। सर्वेभ्यः विनायकचतुर्थी महोत्सवस्य शुभाशयाः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।